Namaste. My name is Sharvi Kulkarni. Om Sri Paramatmane Namaha. Atha Dvadasho Dhyayaha. Bhakti Yogaha. Arjuna Uvacha. Evam Satata Yuktaye. Bhaktastvam Paryupasate. Techa Praksharama Vyaktam. Teshanke Yoga Vittamaha.श्री भगवान उवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेता स्ते मे युक्ततमा मतः एत्वक्षरम निर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कोटस्तमचलं ध्रुवम्सन्नियम् वेन्द्रयग्रामं सर्वत्र समबुद्धः ते प्राप्नुवन्ति मामेव सर्वभूतैते रतः क्लेशोऽधिकतरस्तेषाम् अव्यक्ता सत्त्वचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्विरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येनैव योगेनमां ध्यायन्तु उपासते तेषामहं समुद्धर्ता प्रत्यसंसारसागरा भवान् मे अचिरात्पार्थ मय्येव चित्तचेतसां मय्येव मन आरस्त्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयाः अत चित्तं समारातुं न शक्नोसि मयि स्थिरम्अप्यस्य योगेन ततः माम् इच्छाप्तुं धनञ्जय अप्यसेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वं सिद्धिम् अवाप्स्यसि